श्री शिवतत्त्वस्तोत्रम्। श्री शिवतत्त्वस्तोत्रम्। ॐ श्री गणेशाय नमः। ॐ नमः शिवाय। नमः शिवाय शान्ताय निर्गुणाय महात्मने। सृष्टिस्थितिलयाधार शिवतत्त्वाय ते नमः। न रूपं न च नामास्ति न वर्णो न च गोचरः। सर्वव्यापी चिदानन्दः शिव एकः प्रकाशते। हृदयाम्बुजमध्यस्थं ज्ञानदीपप्रकाशकम् अविद्यान्धकनाशार्थं वन्दे शम्भुं सनातनम्। यत्र जीवः शिवो भाति यत्र विश्वं शिवात्मकम्। तत्त्वमेतत्परं ज्योतिः शिवमेव निरामयम्। देहो देवालयः प्रोक्तो जीवो देवः सनातनः। शिवभावेन यो पश्येत् स मुक्तो नात्र संशयः। अहङ्कार विनिर्मुक्तो दया प्रेम समन्वितः। शिवतत्त्वं विजानाति स एव परमो नरः। ओङ्कारनादसम्भूतं पञ्चाक्षरपरायणम् नित्यं यः स्मरते भक्त्या शिवसायुज्यमाप्नुयातम्। शिवोऽहमिति यो नित्यं भावयेत् शुद्धमानसः। तस्य जीवनं धन्यं स्यात् शिवानन्दवत् प्रवर्तते। यः श्रुतिः यः पठेत् शिवतत्त्वाख्यं स्तोत्रमेतत् समाहितः। तस्य ज्ञानं च भक्तिश्च शान्तिश्चैव अभिवर्धते। इति श्री शिवतत्त्वस्तोत्रम् सम्पूर्णम्। ॐ नमः शिवाय।